मित्राणि, अद्य वयं 32 प्रश्नाः पश्यामः। सहृदयानन्दमहाकाव्यस्य रचयिता कः? कृष्णानन्दः। सामवेदेन सह कस्य सम्बन्धः? जैमिनीयश्रौतसूत्रस्य। कात्यायनश्रौतसूत्रं कस्य वेदस्य? शुक्लयजुर्वेदस्य कात्यायनश्रौतसूत्रम्। पुरुषोत्तममाहात्म्यं कस्मिन् पुराणे उपलभ्यते? स्कन्धपुराणे। सारिपुत्रप्रकरणं केन रचितम्? अश्वघोषेण। अविदितगुणापि सत्कविभणितिः कर्णेषु वमति मधुधारम् इति वाक्यं कस्मिन् काव्ये अस्ति? वासवदत्तायां। सहसा विदधीत न क्रियाम् इति वाक्यं कस्मिन् काव्ये दृश्यते? किरातार्जुनीये। सोमदेवस्य चम्पूकाव्यं किं? यशस्तिलकचम्पूः सोमदेवस्य। नेक्स्ट, भारतामृतमहाकाव्यस्य रचयिता कः? दिवाकरमिश्रः। स्टेम SATEM वर्गमध्ये अंतर्भूता भाषा किम्? अवेस्ता। इंडो यूरोपियन परिवारमध्ये अंतर्भूता भाषा जर्मनिक वा ट्यूटोनिक। नद्यम्बु अत्र इकारस्थाने यकारः कस्मात् भवति? स्थानतः आन्तर्यम्। ई स्थाने किम् आगच्छति? य, अतः स्थानतः आन्तर्यम्। वागीशः वाक् प्लस् ईशः। सत्कार्यं कथं सिद्धम्? असत्कारणात् सत्कार्यं भवति। सांख्यकारिकायां प्रमाणं कतिविधं? त्रिविधम्। रससिद्धान्ते भुक्तिवादस्य प्रवर्तकः भट्टनायकः। अनन्तरं मम्मटेन कतिविधं काव्यं स्वीकृतं? त्रिविधं काव्यं मम्मटस्य। भरतेन नाट्ये कति रसाः स्वीकृताः? 8 रसाः। भरतमुनि तेषां नाट्ये 8 रसाः स्वीकृताः। वैश्यस्य नामान्ते कः शब्दः योजनीयः? गुप्तः। शर्माब्राह्मणस्य वर्माक्षत्रियस्य गुप्तः। वैश्यस्य दासः शूद्रस्य। जन्मतः कस्मिन् मासे शिशोः गृहात् निष्क्रमणं भवति? चतुर्थे मासे। लेट् लकारस्य प्रयोगः कुत्र भवति? वैदिकसंस्कृते लेट् लकारस्य प्रयोगः भवति। धातोः परे अपि उपसर्गः कुत्र उपयुज्यते? प्रयुज्यते छन्दसि। घनाघनः क्षोभणः। घनाघनः इह केन सूत्रेण विसर्जनीयस्य विसर्जनीयः सर्वपरि विसर्जनीयः इति सूत्रेण। सुस्तुतम् अत्र सुः किं कर्म प्रवचनीयः? सांख्यकारिकायां पुरुष अस्तित्वसिद्धिः कथं भवति? भोक्तृभावात्। वेदान्तसारे कति साधनानि? 4 साधनानि। काव्यशोभाकरान् धर्मान् अलङ्कारान् प्रचक्ष्यते इति मतं केन प्रतिपादितं? दण्डिना। नाटकस्य कः अङ्गिरसः? शृङ्गारः। मम्मटेन विप्रलम्भस्य कति भेदाः स्वीकृताः? 5 भेदाः। प्राचीनकाले कति विद्या ब्रह्मचर्याश्रमे अध्यापिताः? 18। गृहस्थस्य पञ्चयज्ञेषु नृयज्ञस्य अर्थः अतिथिपूजनम्। सिंहः इत्यस्य रूपसिद्धिः भवति वर्णविपर्येण। वेदे इमसि इति रूपं कस्य स्थाने भवति? ईमः इति स्थाने। बलिं याचते वसुधां
बलिमित्यत्र कीदृशं कर्म? गौणकर्म। पुण्येन दृष्टो हरिः। पुण्येन इत्यत्र कः हेतुः? क्रियाहेतुः। वेदान्तसारे लिङ्गशरीराणि कति अवयवानि? 17 अवयवानि। तेजसः लक्षणम् उष्णस्पर्शवत् तेजः। वैदग्ध्यभङ्गिभणितिः का वक्रोक्तिः? स्थापकः प्रायेण कां वृत्तिमाश्रित्य नाटकं स्थापयेत्? भारतीं वृत्तिं। विभावेन अनुभावेन व्यक्तः संचरेण तथा। अद्य एतावत्। अनन्तरं पुनः 71 तः 100 पर्यन्तं पश्यामः। धन्यवादः सर्वेभ्यः।